तं काले काल आगते यजते ब्रह्मवादिनो वदन्ते सत्त्वा अध्वर्यो स्यात् यो यतो यज्ञं प्रयुङ्क्ते तदेनं प्रतिष्ठापयते ते स्वाताद्वा अध्वर्युर्यज्ञं प्रयुङ्क्ते देवा गातुविदो गातुं विद्वा गातुमितेत्याह यत एव यज्ञं प्रयुङ्क्ते तदेनं प्रतिष्ठापयते प्रतितिष्ठति प्रजया पशुभिर्यजमानः तस्माद्वाजपेययाजे पोतो मेध्यो दक्षिण्यः प्राङ्द्रवति सोमग्रहैः अमुमेव तैर्लोकमभिजयते प्रत्यङ्क्ष यद्भर्तिर्याथो ऋषो न यत्परोधान्तरस्तु दुर्यात् अकारि वामन्धसो वरी मन्नस्तारि बर्हिः सुप्रायणतमम् विश्रुति दिवि श्रुति एतानि तेत एतान्येतानि ते अग्निये अग्नियेत एतान्येतानि ते अग्निये एनमैनमेनमावेदयति वेदयत्यैनमेनमावेदयति आवेदयति वेदयत्यावेदयत्यन्मनु वेदयत्यावेदयत्यनु वेदयत्यन्मनु वेदयति वेदयत्यन्वेनमेनमनु वेदयति वेदयत्यन्वेनम्